जनगणाङ्गाः प्रथमञ्जायमानपदि समुद्रादुतवापुरीघातस्येनस्यापक्षाहरिणस्याबाहु ओमस्तदियं महिजातन्ते अर्वन् स्कन्दाय नमः आयं गोः कृष्णेरग्रामीदसदन्म कर्पितरं च प्रयन् स्वः नन्दीश्वराय नमः नमोस्तु सर्पेभ्यो जे के च पृथिवी मनुजे अन्तरिक्षेभ्यः सर्पेभ्यो नमः सर्वाय नमः नमः संभवाय च मयो भवाय च नमः सत्कराय च महेश्वराय च नमः शिवाय च शिवतराय च साम्ब सदा शिवाय नमः हस्ते जलमादाय ओम अस्य श्री प्राण प्रतिष्ठापन मंत्रस्य ब्रह्मा विष्णु महेश्वरा ऋषयः ऋग्यजुस्सामानि छन्दांसि क्रियामय बभुः प्राणाख्या देवता आं बीजं ह्रीं शक्तिः क्रों कीलकं शिव प्राण प्रतिष्ठापने विनियोगः।